सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द इति श्रीमद्भागवत महापुराणं तृतीयस्कन्धः अष्टमोऽध्यायः। अथ मैत्रेय उवाच तत्सेवनीयो भतपूर्ववंशो यल्लोकपालो भगवत्प्रधानः बभूवितेगाजितकीर्तिमालां पदे पदे नूतनयस्य भीक्ष्णम् स्तोगं नृणां शुल्लसुखाय दुःखं महद्गतानां विरमाय तस्य प्रवर्तये भागवतं पुराणं यदाग साक्षात् भगवान् ऋषिभ्यः आसीनं उर्व्यां भगवन्तमाद्यं सङ्कर्षणं देवमकुण्ठसत्त्वं विदित्सवस्तत्त्वमतः परस्य कुमारमुख्या मुनयोन्वपृच्छन् स्वं एव दिष्ण्यं बहुमानयन्तं यं वासुदेवाभिधमामनन्ति प्रत्यग्धृताक्षाम्बुजकोशं ईषद् उन्मीलयन्तं विबुधोदयाय वर्धोन्युधार्त्रैः स्वजटाकलापैः उपस्पृशन्तश्चरणोपधानं पद्मं यदार्चन्त्याहि राजकन्याः सप्रेमनाना बलिभिर्वरार्ताः मुहुर्गृह्णन्तो वचसानुराग कल्पत्पदीनास्य कृतानि तज्ञाः किरीटसाहस्रमणिप्रवेक प्रद्योतितोत्तामपनासहस्रम् प्रोक्तं किलैतद् भगवत्तं येन निवृत्तिधर्माभिरताय तेन सनत्कुमाराय स चागपृष्टः साङ्ख्यायनायाङ्ग धृतौ व्रताय साङ्ख्यायनः पारमहंस्य मुख्यो विवक्ष्यमाणो भगवद्विभूतिः जगादसोऽस्मद्गुरवेन्विताय पराशरायात बृहस्पतिश्च प्रोवाच मह्यं स दयाळुरुक्तो मुनिः पुलस्त्येन पुराणमाद्यं स्तोगं तवेतत् कथयामि वत्स श्रद्धालवे नित्यमनुव्रताय उदाप्लुतं विश्वमिदं तदासीद् यन्निद्रयामीलितधृङ्न्यमीलयते अहीन्द्रतल्पे दिशयान एकः प्रदक्षिणः स्वात्मरतौ निरीहः सोऽन्तःशरीरे अर्पितभूतसूक्ष्मः कालात्मिकां शक्तिमुदीरयाणः उवास तस्मिन् सलिले पदे स्वे यथा नलो दारुणिरुद्धवीर्यः चतुर्युगानां च सहस्रमप्सु स्वपन् स्वयोधीरितया स्वशक्त्या कालाज्ञया साधितकर्मतन्त्रो लोकानपीतान् ददृशे स्वदेहे तस्यार्थसूक्ष्माभिनिविष्टदृष्टेः अन्तर्गतोऽर्थो रजसा तनीयान् गुणेन कालानुगतेन विद्धः सूक्ष्यं तथा विद्यत नाभिदेशात् पद्मकोशः सहसोदतिष्ठते कालेन कर्म प्रतिबोधनेन स्वरोचिषा तत्सलिलं विशालं विद्योतयन्नर्क इवात्मयोनिः तल्लोकपद्मं सवुयेव विष्णुः प्राविविशत् सर्वगुणावभासं तस्मिन् स्वयं वेदमयो विधाता स्वयंभुवं यं स्म वदन्ति सोऽभूत् तस्यां स चाम्भोरुगकर्णिकायाम् अवस्थितो लोकमपश्यमानः परिक्रमन् व्योम्नि विवृत्तनेत्रः चत्वारि लेभ्यानुदिशं मुखानि तस्माद् युगान्त श्वसनावघूर्ण जलोर्मिचक्रात् सलिलाद् विरूढम् उपाश्रितः कञ्चमो लोकतत्त्वं नात्मानमद्धा विदधादि देवः स एष योऽसौ अहमब्जपृष्ठ
एतत् कुतो वाब्जमनन्यदप्सु अस्ति यदत्तादि इह किञ्चनैतद् अधिष्ठितं यत्र सदानुभाव्यं स इत्थमुद्वीक्ष्य तदब्जनाल नाडीभिरन्तर्जलमाविवेश नार्वागतस्तकरणाळनाळ नाभिं विचिन्वन्तदविन्दताजः तमस्य पारे विदुरात्मसर्गं विचिन्वतो भूत्सु महान् त्रिनेमिः यो देहबाजां भयमीरयाणः परीक्षिणोत्यायुरजस्य हेतिः ततो निवृत्तो अप्रतिलब्धकामः वदिष्ण्यमासाद्य पुनः स देवः शनैर्जितश्वासनिवृत्तचित्तो न्यषीधदारूढसमाधियोगः कायेन सोऽजः पुरुषायुषाभिः प्रवृत्तयोगेन विरूढबोधः स्वयं तदन्तर्हृदयेव भातम् अपश्यतापश्यत यन्न पूर्वम् मृणालगौरायतशेषभोग पर्यङ्क एकं पुरुषं शयानम् पनात्तपत्रायुत मूर्धरध्नधियुभिर्हतध्वान्तयुगान्ततो ये प्रेक्षां क्षिपन्तं हरितोपलाध्रेये सन्ध्याभ्रनीवेर्वुरुरुक्ममूर्ध्नग रत्नोदधारौषधि सौमनस्य वनस्रजो वेणुभुजाङ्घ्रिपाङ्घ्रिः आयामतो विस्तरत स्वमानदेयेन लोकत्रयसङ्ग्रहेण विचित्रदिव्याभरणांशुकानां कृतश्रियापाश्रितवेषदेहं पुंसां स्वकामाय विविक्तमार्गैः अभ्यर्चतां कामदुकाङ्घ्रिपद्मं प्रदर्शयन्तं कृपयानकेन्दुमयूकभिन्नाङ्गुळि चारुपत्रं मुखेन लोकार्तिहरस्मितेन परे स्फुरत्कुण्डलमण्डितेन शोणायितेनादरबिम्बभासा प्रत्यर्हयन्तं सुनसेन सुभ्रुवा कदम्बकिञ्चल्कपिशङ्गवाससा स्वलङ्कृतं मेखलया नितम्बे हारेण चानन्तधनेन वत्स श्रीवत्सवक्षस्थलवल्लभेन परार्ध्यकेयूरमणिप्रवेक पर्यस्तदोर्दण्डसहस्रशाकम् अव्यक्तमूलं भवनाङ्घ्रिपेन्द्रम् अहीन्द्रभोगैरधिवीतवल्शम् चराचरौको भगवन्महेन्द्रम् अहीन्द्रबन्धुं सलिलोपगूढम् किरीटसाहस्रहिरण्यशृङ्गम् आविर्भवत्कौस्तुभरत्नगर्भम् नवीतमाम्नाय मधुव्रतश्रिया स्वकीर्तिमय्या वनमालया हरिं सूर्येन्दुवायुवाग्न्यघमं त्रिधामभिः परिक्रमत्प्राधनिकैर्धुरासदं तर्ह्येव तन्नाभिसरसरोजम् आत्मानमम्ब श्वसनं वियच्छ ददर्श देवो जगतो विधाता नातः परं लोकविसर्गदृष्टिः सकर्म बीजं रजसोपरक्तः प्रजाः सिसृक्षन्नियधेव दृष्ट्वा अस्तोद्विसर्गाभिमुखस्तं येढ्यम् अव्यक्तवर्त्मन्यभिवेशितात्मा। ओम इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां तृतीयस्कन्धे अष्टमोऽध्यायः। सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द।